महागणाधिपतये नमः। मम वक्त्रे सरस्वती तिष्ठतु। हरिः ॐ। देवी पज्जन्यसुवरीः पुत्रवत्वाय मे सुता अपास्नुष्टिमपारक्षः अपास्नुष्टिमपारगम् अपाग्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजितागश्च भुवनं देवसुवरीः आदित्यानदितं देवीं योनिनोर्धमुधीशता। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुभागं सस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणाश्च ऋषयो वातरसनाः प्रतिष्ठागं सतदाहि समाहितासो सहस्राधायं शिवानः सन्तमा भवन्तु दिव्या आप ओषधयः सुमृढीका सरस्वती माते व्योमसन्धृसी। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति। ॐ आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यत्तपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पज्जन्यो वा अपामायतनम् आयतनवान् भवति यः पज्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पज्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो ओप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। ॐ इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यसूनुक्ता अपागम्द्रसमुदयगं सन् सूर्ये शुक्रगं समाभृतम् अपागम्रसस्य यो रसः तम्बो गृह्णाम्युत्तममिति इमै वै लोका अपागम्रसः
ते मुष्मिन्नादित्ये समाभृताः जानुदग्नेमुत्तरवेदिघ्नात्वा अपां पूरयित्वा गुल्फदग्नम् हरिः ओम्।